कटाक्षशतकम्। मोहान्धकारनिवहं विनिहन्तुमीडे मूकात्मनामपि महाकवितावदान्यान् श्रीकाञ्चिदेशशिशिरीकृतिजागरूकानेकाम्रनाथतरुणीकरुणावलोकान् मातर्जयन्ति ममताग्रहमोक्षणानि माहेन्द्रनीलरुचिशिक्षणदक्षिणानि कामाक्षिकल्पितजगत्त्रयरक्षणानि त्वद्वीक्षणानि वरदानविचक्षणानि आनङ्गतन्त्रविधिदर्शितकौशलानाम् आनन्दमन्दपरिघूर्णितमन्थराणां तारल्यमम्ब तव ताडितकर्णसीम्नां कामाक्षि खेलति कटाक्षनिरीक्षणानां कल्लोलितेन करुणारसवेल्लितेन कल्माषितेन कमनीयमृदुस्मितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षितेन शिशिरीकुरु वीक्षितेन साहाय्यकं गतवती मुहुरर्जुनस्य मन्दस्मितस्य परितोषितभीमचेताः कामाक्षि पाण्डवचमूरिव तावकीना कर्णान्तिकं चलति हन्त कटाक्षलक्ष्मीः अस्तं क्षणान्नयतु मे परितापसूर्यम् आनन्दचन्द्रमसमानयतां प्रकाशं कालान्धकारसुषुमां कलयन्ति गन्ते कामाक्षि कोमलकटाक्षनिशागमस्ते ताटङ्कमौक्तिकरुचाङ्कुरदन्तकान्तिः कारुण्यहस्तिपशिखामणिनाधिरूढः उन्मूलयत्वशुभपादपमस्मदीयं कामाक्षि तावककटाक्षमतङ्गजेन्द्रः छायाभरेण जगतां परितापहारी ताटङ्करत्नमणितल्लजपल्लवश्रीः कारुण्यनाम विकिरन्मकरन्दजालं कामाक्षि राजति कटाक्षसुरद्रुमस्ते सूर्याश्रयप्रणयिनी मणिकुण्डलां शुलौहित्यकोकनदकाननमाननीया यान्ति तव स्मरहराननकान्तिसिन्धुं कामाक्षि राजति कटाक्षकलिन्दकन्या प्राप्नोति यं सुकृतिनं तव पक्षपातात् कामाक्षि वीक्षणविलासकलापुरन्ध्री सद्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान्नितान्तमनयोरिदमैकमत्यं यान्ति सदैव मरुतामनुकूलभावं भ्रूवल्लिशक्रधनुरुल्लसितारसार्द्रा कामाक्षि कौतुकतरङ्गितनीलकण्ठा कादम्बिनीव तव भाति कटाक्षमाला गङ्गाम्भसि स्मितमये तपनात्मजेव गङ्गाधरो रसिनवोत्पलमालिकेव वक्त्रप्रभासरसि शैवलमण्डलीव कामाक्षि राजति कटाक्षरुचिच्छटाते संस्कारतः किमपि कन्दलितान् रसज्ञकेदारसीम्नि सुधियामुपभोगयोग्यान् कल्याणसूक्तिलहरी कलमाङ्कुरान्नः कामाक्षि पक्ष्मलयतु त्वदपाङ्गमेघः चाञ्चल्यमेव नियतं कलयन् प्रकृत्या मालिन्यभूश्रुतिपथाक्रमजागरूकः कैवल्यमेव किमु कल्पयते नतानां कामाक्षि चित्रमपि ते करुणाकटाक्षः सञ्जीवने जननि चूतशिलीमुखस्य सम्मोहने शशिकिशोरकशेखरस्य संस्तम्भने च ममताग्रहचेष्टितस्य कामाक्षि वीक्षणकला परमौषधं ते नीलोऽपि रागमधिकं जनयन् पुरारेर्लोलोऽपि भक्तिमधिकां दृढयन्नराणां
वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः कामद्रुहो हृदययन्त्रणजागरूका कामाक्षि चञ्चलदृगञ्चलमेखला ते आश्चर्यमम्ब भजतां झटिति स्वकीयसम्पर्क एव विधुनोति समस्तबन्धान् कुण्ठीकरोतु विपदं मम कुञ्चितभ्रूचापाञ्चितश्रितविदेहभवानुरागः रक्षोपकारमनिशं जनयन् जगत्यां कामाक्षि राम इव ते करुणाकटाक्षः श्रीकामकोटिशिवलोचनशोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्भसार्द्रमचिरात् प्रचुरेण शङ्के केदारमम्ब तव केवलदृष्टिपातम् माहात्म्यशेवधिरसौ तव दुर्विलङ्घ्य संसारविन्ध्यगिरिकुण्ठनकेलिचुञ्चुः धैर्यां बुद्धिं पशुपतेश्चुलकीकरोति कामाक्षि वीक्षणविजृम्भणकुम्भजन्मा पीयूषवर्षशिशिरा स्फुटदुत्पलश्रीमैत्री निसर्गमधुरा कृततारकाप्तिः कामाक्षि संश्रितवती वपुरष्टमूर्तेः ज्योत्स्नायते भगवती त्वदपाङ्गमाला अम्बस्मरप्रतिभटस्य वपुर्मनोज्ञम् अम्भोजकाननमिवाञ्छितकण्टकाभम् भृङ्गीव चुम्बति सदैव सपक्षपाता कामाक्षि कोमलरुचिस्त्वदपाङ्गमाला केशप्रभापटलनीलवितानजाले कामाक्षि कुण्डलमनिच्छविदीपशोभे शङ्के कटाक्षरुचिरङ्गतले कृपाख्या शैलूषिका नटति शङ्करवल्लभेते अत्यन्तशीतलमतन्द्रयतु क्षणार्धम् अस्तोकविभ्रममनङ्गविलासकन्दम् अल्पस्मिताधृतमपारकृपाप्रवाहम् अक्षिप्ररोहमचिरान्मयि कामकोटि मन्दाक्षरागतरलीकृतिपारतन्त्र्यात् कामाक्षि मन्थरतरां त्वदपाङ्गडोलाम् आरुह्य मन्दमतिकौतुकशालिचक्षुः आनन्दमेति मुहुरर्धशशाङ्कमौलेः त्रयम्बकं त्रिपुरसुन्दरि हर्म्यभूमिरङ्गं विहारसरसी करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयं कामाक्षि विश्वमपि वीक्षणभूभृतस्ते वागीश्वरी सहचरी नियमेन लक्ष्मीः भ्रुवल्लरी वशकरी भुवनानि गेहम् रूपं त्रिलोकनयनामृतमम्ब तेषां कामाक्षि येषु तव वीक्षणपारतन्त्री माहेश्वरं झटिति मानसमीनमम्ब कामाक्षि धैर्यजलधौ नितरां निमग्नं जालेन शृङ्खलयति त्वदपाङ्गनाम्ना विस्तारितेन विषमायुधदाशकोऽसौ उन्मथ्यबोधकमलाकरमम्बजाड्यस्तम्बेरमं मम मनो विपिने भ्रमन्तम् कुण्ठीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावककटाक्षमहाङ्कुशेन उद्वेलितस्तबकितैर्ललितैर्विलासैः उत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरमनुग्रहकेसरीन्द्रः स्नेहार्द्रतां विदलितोत्पलकान्तिचोरां जेतारमेव जगदीश्वरि जेतु कामः
मानोद्धतो मकरकेतुरसौ धुनीते कामाक्षि तावककटाक्षकृपाणवल्लीं श्रौतीं व्रजन्नपि सदा सरणिं मुनीनां कामाक्षि सन्ततमपि स्मृतिमार्गगामी कौटिल्यमम्बकतमस्थिरतां च धत्ते चौर्यं च पङ्कजरुचां त्वदपाङ्गपातः नित्यं श्रुतेः परिचितौ यतमानमेव नीलोत्पलं निजसमीपनिवासलोलं प्रीत्यैव पाठयति वीक्षणदेशिकेन्द्रः कामाक्षि किन्तु तव कालिमसम्प्रदायम् भ्रान्त्वा मुहुस्तबकितस्मितफेनराशौ कामाक्षि वक्त्ररुचिसञ्चयवारिराशौ आनन्दति त्रिपुरमर्दननेत्रलक्ष्मीः आलम्ब्य देवि तव मन्दमपाङ्गसेतुं श्यामा तव त्रिपुरसुन्दरिलोचनश्रीः कामाक्षि कन्दलितमेदुरतारकान्तिः ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धामहो कुवलयश्च तथा चकोरैः कालाञ्जनं च तव देवि निरीक्षणं च कामाक्षि साम्यसरणिं समुपैति कान्त्या निःशेषनेत्रसुलभं जगतीषु पूर्वमन्यत्रिनेत्रसुलभं तुहिनाद्रिकन्ये धूमाङ्कुरो मकरकेतनपावकस्य कामाक्षि नेत्ररुचिनीलिमचातुरीते अत्यन्तमद्भुतमिदं नयनत्रयस्य हर्षोदयं जनयते हरिणाङ्कमौलेः आरम्भलेशसमये तव वीक्षणस्य कामाक्षि मूकमपि वीक्षणमात्रनम्रं सर्वज्ञता सकललोकसमक्षमेव कीर्तिस्वयं वर्णमाल्यवती वृणीते कालाम्बुवाह इव ते परितापहारी कामाक्षि पुष्करमतः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्रीमन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि गुरुप्रसादसाहाय्यकेन विचरन्नपवर्गमार्गे संसारपङ्कनिचयेन पतत्यमून्ते कामाक्षि गाढमवलम्ब्य कटाक्षयष्टिम् कामाक्षि सन्ततमसौ हरिनीलरत्नस्तम्भे कटाक्षरुचिपुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैर्मम चित्तहस्ती स्तम्भं च बन्धमपि मुञ्चति हन्तचित्रम् कामाक्षि कार्ष्ण्यमपि सन्ततमञ्जनं च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यमन्वहमनञ्जनतां च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति मन्दस्मितस्तबकितं मणिकुण्डलांशुस्तोमप्रवालरुचिरं शिशिरीकृताशं कामाक्षि राजति कटाक्षरुचेः कदम्बम् उद्यानमम्बकरुणा हरिणेक्षणायाः कामाक्षि तावककटाक्षमहेन्द्रनीलसिंहासनं श्रितवतो मकरध्वजस्य साम्राज्यमङ्गलविधौ मणिकुण्डलश्रीः नीराजनोत्सवतरङ्गितदीपमाला मातः क्षणं स्नपय मां तव वीक्षितेन मन्दाक्षितेन सुजनैरपरोक्षितेन कामाक्षि कर्मतिमिरोत्करभास्करेण श्रेयस्करेण मधुपत्युतितस्करेण प्रेमापगापयसि मज्जनमारचय्य युक्तस्मितां शुकृतभस्मविलेपनेन
कामाक्षि कुण्डलमनित्युतिभिर्जटालः श्रीकण्ठमेव भजते तव दृष्टिपातः कैवल्यदाय करुणारसकिङ्कराय कामाक्षि कन्दलितविभ्रमशङ्कराय आलोकनाय तव भक्तशिवङ्कराय मातर्नमोऽस्तु परतन्त्रितशङ्कराय साम्राज्यमङ्गलविधौ मकरध्वजस्य लोलालकालिकृततोरणमाल्यशोभे कामेश्वरि प्रचलदुत्पलवैजयन्ती चातुर्यमेति तव चञ्चलदृष्टिपातः मार्गेण मञ्जुकचकान्तितमोवृतेन मन्दायमानगमना मदनातुरासौ कामाक्षि दृष्टिरयते तव शङ्कराय सङ्केतभूमिमचिरादभिसारिकेव व्रीडानुवृत्तिरमणीकृतसाहचर्या शैवालितां गलरुचा शशिशेखरस्य कामाक्षि कान्तिसरसीं त्वदपाङ्गलक्ष्मीः मन्दं समाश्रयति मज्जनखेलनाय काषायमंशुकमिव प्रकटं दधानो माणिक्यकुण्डलरुचिं ममताविरोधी श्रुत्यन्तसीमनिरतः सुतरां चकास्ति कामाक्षि तावककटाक्षयतीश्वरोऽसौ पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलदमे चकिमा ततस्ते कामाक्षि शून्यमुपमानमपाङ्गलक्ष्म्याः शृङ्गारविभ्रमवती सुतरां सलज्जा नासाग्रमौक्तिकरुचा कृतमन्दहासा श्यामा कटाक्षसुषमा तव युक्तमेतत् कामाक्षि चुम्बति दिगम्बरवक्त्रबिम्बम् नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षि तुल्य इति ते कथमामनन्ति शैत्येन निन्दति यदन्वहमिन्दुपादान् पाथोरुहेन यदसौ कलहायते च ओष्टप्रभापटलविद्रुममुद्रिते ते भ्रूवल्लिवीचिसुभगे मुखकान्तिसिन्धौ कामाक्षि वारिभरपूरणलम्बमानकालाम्बुवाहसरणिं लभते कटाक्षः मन्दस्मितैर्धवलिता मणिकुण्डलांशुसम्पर्कलोहितरुचिस्त्वदपाङ्गधारा कामाक्षि मल्लिकुसुमैर्नवपल्लवैश्च नीलोत्पलैश्च रचितेव विभाति माला कामाक्षि शीतलकृपारसनिर्झराम्बः सम्पर्कपक्ष्मलरुचिस्त्वदपाङ्गमाला गोभिः सदा पुररिपोरभिलक्ष्यमाणा दूर्वाकदम्बकविडम्बनमातनोति हृत्पङ्कजं मम विकासयतु प्रमुष्णनुल्लासमुत्पलरुचेस्तमसां निरोद्धा दोषानुषङ्गजडतां जगतान्धुनानः कामाक्षि वीक्षणविलासदिनोदयस्ते चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावककटाक्षतमः प्ररोरः प्रत्यङ्मुखं तु नयनं स्तिमितं मुनीनां प्राकाश्यमेव नयतीति परं विचित्रम् कामाक्षि वीक्षणरुचा युधि निर्जितं ते नीलोत्पलं निरवशेषगताभिमानम् आगत्य तत्परिसरं श्रवणावतं सव्याजेन नूनमभयार्थनमातनोति आश्चर्यमम्बमदनाभ्युदयावलम्बः कामाक्षि चञ्चलनिरीक्षणविभ्रमस्ते
धैर्यं विधूय तनुते हृदि रागबन्धं शम्भोस्तदेव विपरीततया मुनीनां जन्तोः सकृत्प्रणमतो जगदीढ्यतां च तेजस्वितां च निशितां च मतिं सभायां कामाक्षिमाक्षिकझरीमिव वैखरीं च लक्ष्मीं च पक्ष्मलयति क्षणवीक्षणं ते कादम्बिनी किमयते न जलानुषङ्गं भृङ्गावली किमुररी कुरुते न पद्मम् किं वा कलिन्दतनया सहतेन भङ्गं कामाक्षि निश्चयपदं न तवाक्षि लक्ष्मीः काकोलपावकतृणीकरणेऽपि दक्षः कामाक्षि बालकसुधाकरशेखरस्य अत्यन्तशीतलतमोऽप्यनुपारतं ते चित्तं विमोहयति चित्रमयं कटाक्षः कार्पण्यपूरपरिवर्धितमम्बमोहकन्दोद्गतं भवमयं विषपादपं मे तुङ्गं छिनत्तु तुहिनाद्रिसुते भवत्याः काञ्चीपुरेश्वरि कटाक्षकुठारधारा कामाक्षि घोरभवरोगचिकित्सनार्थमभ्यर्थ्य देशिककटाक्षभिषक्प्रसादात् तत्रापि देवि लभते सुकृती कदाचिदन्यस्य दुर्लभमपाङ्गमहौषधं ते कामाक्षि देशिककृपाङ्कुरमाश्रयन्तो नानातपोनियमनाशितपाशबन्धाः वासालयं तव कटाक्षममुं महान्तो लब्ध्वा सुखं समधियो विचरन्ति लोके साकूतसंलपितसंभृतमुग्धहासं व्रीडानुरागसहचारिविलोकनं ते कामाक्षि कामपरिपन्थिनि मारवीरसाम्राज्यविभ्रमदशां सफलीकरोति कामाक्षि विभ्रमबलैकनिधिर्विधाय ब्रूवल्लिचापकुटिलीकृतिमेव चित्रम् स्वाधीनतां तव निनाय शशाङ्कमौलेरङ्गार्धराज्यसुखलाभमपाङ्गवीरः कामाङ्कुरैकनिलयस्तव दृष्टिपातः कामाक्षि भक्तमनसां प्रददातु कामान् रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनां कालाम्बुवाहनिवहैः कलहायते ते कामाक्षि कालिममदेन सदा कटाक्षः चित्रं तथापि नितराममुमेव दृष्ट्वा सोत्कण्ठ एव रमते किल नीलकण्ठः कामाक्षि मन्मथरिपुं प्रतिमारतापमोहान्धकारजलदागमनेन नृत्यं दुष्कर्म कञ्चुकिकुलं कबलीकरोतु व्यामिश्रमे चकरुचिस्त्वदपाङ्गकेकी कामाक्षि मन्मथरिपोरवलोकनेषु कान्तं पयोजमिव तावकमक्षिपातम् प्रेमागमो दिवसवद्विकचीकरोति लज्जाभरो रजनिवन्मुकुलीकरोति मुको विरिञ्चति परं पुरुषः कुरूपः कन्दर्पतित्रिदशराजति किं पचानः कामाक्षि केवलमुपक्रमकाल एव लीलातरङ्गितकटाक्षरुचः क्षणं ते नीलालका मधुकरन्ति मनोज्ञनासा मुक्तारुचः प्रकटकन्दभिसाङ्कुरन्ति कारुण्यमम्बमकरन्दति कामकोटि मन्ये ततः कमलमेव विलोचनं ते आकाङ्क्ष्यमाणफलदानविचक्षणायाः कामाक्षि तावककटाक्षककामधेनोः
सम्पर्क एव कथमम्ब विमुक्तपाशबन्धास्फुटं तनुभृतः पशुतां त्यजन्ति संसारघर्मपरितापजुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारि निषेचनन्ति प्रेमाम्बुराशि सततस्नपितानि चित्रं कामाक्षि तावककटाक्षनिरीक्षणानि सन्धुक्षयन्ति मुहुरिन्धनराशिरीत्या मारद्रुहो मनसि मन्मथचित्रभानुं कालाञ्जनप्रतिभटं कमनीयकान्त्या कन्दर्पतन्त्रकलया कलितानुभावम् काञ्चीविहाररसिके कलुषार्तिचोरं कल्लोलयस्वमयिते करुणाकटाक्षम् क्रान्तेन मन्मथमदेन विमोह्यमानः स्वान्तेन चूततरुमूलगतस्य पुंसः कान्तेन किञ्चिदवलोकय लोचनस्य प्रान्तेन मां जननि काञ्चीपुरी विभूषे कामाक्षि केऽपि सुजनास्त्वतपाङ्गसङ्गे कण्ठेन कन्दलितकालिमसम्प्रदायाः उत्तंसकल्पितचकोरकुटुम्बपोषा नक्तन्दिवप्रसवभूनयना भवन्ति नीलोत्पलप्रसवकान्तिनिदर्शनेन कारुण्यविभ्रमजुषा तव वीक्षणेन कामाक्षि कर्मजलधेः कलशीसुतेन पाशत्रयाद्वयममी परिमोचनीयाः अत्यन्तचञ्चलमकृत्रिममञ्जनं किं झङ्कारभङ्गिरहिता किमु भृङ्गमाला धूमाङ्कुरः किमु हुताशनसङ्गहीनः कामाक्षि नेत्ररुचिनीलिमकन्दलीते कामाक्षि नित्यमयमञ्जलिरस्तु मुक्तिबीजाय विभ्रममदोदय घूर्णिताय कन्दर्पदर्प पुनरुद्भवसिद्धिदाय कल्याणदाय तव देवि दृगञ्चलाय दर्पाङ्कुरो मकरकेतनविभ्रमाणां निन्दाङ्कुरो विदलितोत्पलचातुरीणां दीपाङ्कुरो भवतमिस्रकदम्बकानां कामाक्षि पालयतु मां त्वदपाङ्गपातः कैवल्यदिव्यमणिरोहणपर्वतेभ्यः कारुण्यनिर्झरपयः कृतमज्जनेभ्यः कामाक्षि किङ्करितशङ्करमानसेभ्यस्तेभ्यो नमोऽस्तु तव वीक्षणविभ्रमेभ्यः अल्पीय एव नवमुत्पलमम्बहीना मीनस्य वा सरणिरम्बुरुहां च किं वा दूरे मृगीदृगसमञ्जसमञ्जनं च कामाक्षि वीक्षणरुचौ तव तर्कयामः मिश्रीभवत्करलपङ्किलशङ्करोरः सीमाङ्गणे किमपि रिङ्खणमादधानः हेलावधूतललितश्रवणोत्पलोऽसौ कामाक्षि बाल इव राजति ते कटाक्षः प्रौढीकरोति विदुषां नवसूक्तिधाटी चूताटवीषु बुधकोकिललाल्यमानम् माध्वीरसं परिमलं च निरर्गलं ते कामाक्षि वीक्षणविलासवसन्तलक्ष्मीः कूलङ्कषं वितनुते करुणाम्बुवर्षी सारस्वतं सुकृतिनः सुलभं प्रवाहं तुच्छीकरोति यमुनाम्बुतरङ्गभङ्गीं कामाक्षि किं तव कटाक्षमहाम्बुवाहः जागर्ति देवि करुणाशुकसुन्दरी ते ताटङ्करत्नरुचिदाडिमखण्डशोणे
कामाक्षि निर्भरकटाक्षमरीचिपुञ्ज माहेन्द्रनीलमणिपञ्जरमध्यभागे कामाक्षि सत्कुवलयस्य सगोत्रभावादाक्रामतिश्रुतिमसौ तव दृष्टिपातः किञ्च स्फुटं कुटिलतां प्रकटीकरोति भ्रूवल्लरी परिचितस्य फलं किमेतत् एषा तवाक्षि सुषमा विषमायुधस्य नाराचवर्षलहरी नगराजकन्ये शङ्के करोति शतधा हृतिधैर्यमुद्रां श्रीकामकोटियदसौ शिशिरांशुमौलेः बाणेन पुष्पधनुषः परिकल्प्यमानत्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशस्तव कामकोटि शोणेन शोषय शिवे मम शोकसिन्धुम् मारद्रुहा मुकुटसीमनिलाल्यमाने मन्दाकिनी पयसिते कुटिलं चरिष्णुः कामाक्षि कोपरभसाद्वलमानमीनसन्देहमङ्कुरयति क्षणमक्षिपातः कामाक्षि संवलितमौक्तिककुण्डलांशु चञ्चत्सितश्रवणचामरचातुरीकः स्तम्भे निरन्तरमपाङ्गमये भवत्या बद्धश्चकास्ति मकरध्वजमत्तहस्ती यावत्कटाक्षरजनी समयागमस्ते कामाक्षि तावदचिरान्नमतां नराणाम् आविर्भवत्यमृतदीधितिबिम्बमम्ब संविन्मयं हृदयपूर्वगिरीन्द्रशृङ्गे कामाक्षि कल्पविटपीव भवत्कटाक्षो दित्सु समस्तविभवं नमतां नराणां भृङ्गस्य नीलनलिनस्य च कान्तिसम्पत्सर्वस्वमेव हरतीति परं विचित्रम् अत्यन्तशीतलमनर्गलकर्मपाककाकोलहारिसुलभं सुमनोभिरेतत् पीयूषमेव तव वीक्षणमम्ब किन्तु कामाक्षि नीलमिदमित्ययमेव भेदः अज्ञातभक्तिरसमप्रसरद्विवेकमत्यन्तगर्वमनधीत समस्तशास्त्रम् अप्राप्तसत्यमसमीपगतं च मुक्तेः कामाक्षि मामवतु ते करुणाकटाक्षः पातेन लोचनरुचेस्तव कामकोटि पोतेन पातकपयोधिभयातुराणां पूतेन तेन नवकाञ्चनकुण्डलांशुवीतेन शीतलय भूधरकन्यके माम् इति कटाक्षशतकं सम्पूर्णं। हरिः ओम्। श्रीजगदम्बार्पणमस्तु।